पृथिव्यां त्रीणि रत्नानि जलमन्नं सुभाषितं मूर्खैः पाषाणखण्डेषु रत्नसंज्ञा विधीयते। वरमेको गुणिपुत्रो न च मूर्खशतान्यपि एकश्चन्द्रोष्टमो हन्ति न च तारागणा अपि। अभिवादनशीलस्य नित्यं वृद्धोपसेविनः चत्वारि तस्य वर्धन्ते आयुर्विद्ययशोबलम्। नाभिषेको न संस्कारः सिंहस्य क्रियते मृगैः विक्रमार्जितराजस्य स्वयमेव मृगेन्द्रता। श्रव एव परो यज्ञः श्रम एव परं तपः नास्ति किञ्चित् श्रमासाध्यं तेन श्रमपरो भव। येषां न विद्या न तपो न दानं ज्ञानं न शीलं न गुणो न धर्मः ते मर्त्यलोके भूरि भारभूता मनुष्यरूपेण मृगाश्चरन्ति। धन्यवादम्।